ॐ श्रीरामरूपाय नमः। ॐ कृष्णाय नमः। ॐ गङ्गाप्रसादसंज्ञकाय नमः। ॐ कृष्णाय नमः। ॐ कृष्णस्वरूपाय नमः। ॐ शान्ताय नमः। ॐ शान्तिदाय नमः। ॐ विश्वपावनाय नमः। ॐ विश्वभद्रे नमः। ॐ मालिन्याय नमः। ॐ ब्रह्मचारिणे नमः। ॐ सुदेन्द्रियाय नमः। ॐ दुर्गाय नमः। ॐ रामगुरुवे नमः। ॐ मालिने नमः। ॐ रामराक्षाय नमः। ॐ कबीरदाय नमः। ॐ वीराय नमः। ॐ वीरमालाय नमः। ॐ मुनिप्रदाय नमः। ॐ जगन्मङ्गलाय नमः। ॐ पुण्याय नमः। ॐ पुण्यसवरकृतयाय नमः। ॐ पुण्यगतये नमः। ॐ पुण्यगीताय नमः। ॐ जगत्पावनपावनाय नमः। ॐ देवेशाय नमः। जगत्पाराय नमः। ॐ रामभक्तिदायकाय नमः। ॐ धात्रे नमः। ॐ ध्येयाय नमः। ॐ भगाय नमः। ॐ साक्षरे नमः। ॐ चैत्रे नमः। ॐ चैतन्यविग्रहाय नमः। ॐ ज्ञानाय नमः। ॐ प्रलयाय नमः। ॐ साराय नमः। ॐ जगत्प्रयाय नमः। ॐ समीरणाय नमः। ॐ विविधप्रियाय नमः। ॐ चोराय नमः।